स्वदा स्तोत्र। स्वदोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वदा स्वदा स्वदेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलवाप्नोति कालस्य तर्पणस्य च। श्राद्धकाले स्वदा स्तोत्रं यः शृणोति समाहितः लभेत् श्रद्धवशताना च पुण्यमेव न संशयः। स्वदा स्वदा स्वदेत्येवं त्रिसन्ध्या यः पठेन्नरः प्रिया विनीतां स लभेत् साध्वी पुत्रं गुणान्वितम्। पितॄणां प्राणतुल्या त्वां द्विजजीवनरूपिणी श्राद्धधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्गच्छ मन्मनस पितॄणां तुष्टिहेतवे साम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुव्रते अविर्भावस्थिरो भावः सृष्टौ च प्रलये तव। ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणाम्। पुरासीस्त्वं स्वदा गोपी गोलोके राधिका सखी धृतो रसि स्वदात्मानं कृतं तेन स्वदा स्मृता। इत्येव मुक्ता स ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वदा सविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वदा स्तोत्रमिदं पुण्यं शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्री ब्रह्मवैवर्त महापुराणे प्रकृतिखण्डे ब्रह्मकृतं स्वदा स्तोत्र संपूर्णम्।